आवर्तनो निवृत्तात्मा, आवर्तनो निवृत्तात्मा, संवृतः संप्रमर्दनः, आवर्तनो निवृत्तात्मा, संवृतः संप्रमर्दनः, आवर्तनो निवृत्तात्मा, संवृतः संप्रमर्दनः, अहस्संवर्तको वह्नि, अनिलो धरणीधरः, अनिलो धरणीधरः, अहस्संवर्तको वह्निरनिलो धरणीधरः, अहस्संवर्तको वह्निरनिलो धरणीधरः, सुप्रसादः प्रसन्नात्मा, सुप्रसादः प्रसन्नात्मा, विश्वधृग् विश्वभुग् विभुः, विश्वधृग् विश्वभुग् विभुः, सुप्रसादः प्रसन्नात्मा, विश्वधृग् विश्वभुग् विभुः, सुप्रसादः प्रसन्नात्मा, विश्वधृग् विश्वभुग् विभुः, सत्कर्ता सत्कृतः साधुः, जह्नुर्नारायणो नरः, सत्कर्ता सत्कृतः साधुर्जह्नुर्नारायणो नरः, असंख्येयो प्रमेयात्मा, विशिष्टशिष्टकृच्छुचिः, असंख्येयो प्रमेयात्मा, विशिष्टशिष्टकृच्छुचिः, असंख्येयो प्रमेयात्मा, विशिष्टशिष्टकृच्छुचिः, सिद्धार्थसिद्धसंकल्पः, सिद्धिदसिद्धिसाधनः, सिद्धार्थसिद्धसंकल्पसिद्धिदसिद्धिसाधनः, सिद्धार्थसिद्धसंकल्पसिद्धिदसिद्धिसाधनः, वृषाहि वृषभो विष्णुः, वृषपर्वा वृषोदरः, वृषाहि वृषभो विष्णुर्वृषपर्वा वृषोदरः, वर्धनो वर्धमानश्च
विविक्त श्रुति सागरः, विविक्त श्रुति सागरः, वर्धनो वर्धमानश्च विविक्त श्रुति सागरः, वर्धनो वर्धमानश्च विविक्त श्रुति सागरः।